नमः सर्वेभ्यः। अत्र एकः महिलासङ्घः वर्तते। सङ्घे अद्य महिलाः कस्मिन् विषये चर्चां कुर्वन्ति इति पश्यामः वा? आगच्छन्तु। हे श्रुति, भवत्याः श्वशुरस्य आरोग्यम् इदानीं कथम् अस्ति? इदानीं तु सम्यक् अस्ति, अतः एव आगतवती। ओ अस्तु अस्तु, उत्तमं तर्हि। सहने, भवत्याः पतिः विदेशात् आगतवान् वा? आम् आम्, सः गुरुवासरे एव आगतवान्। मम कृते नूतनघटीम् आनीतवान् अस्ति, पश्यतु। एवं वा, बहु सुन्दरम्। ओ 5 जातं, समयः जातः, ताः इतोपि न आगतवत्यः एव। हरि ओम्, आगच्छन्तु आगच्छन्तु, उपविशन्तु। किमर्थम् एतावान् विलम्बः? भवती जानाति एव, वयं दूरतः आगच्छामः। बेङ्गलूरु मध्ये तु सर्वदा वाहनसम्मर्दः भवत्येव, अतः विलम्बः जातः। तत् तु सत्यं, चिन्ता नास्ति। तर्हि वयं चर्चां प्रारम्भं कुर्मः वा? आम् आम्, कुर्मः। सख्यः, गतमासे वयं प्लास्टिक् निर्मूलनविषये चिन्तितवत्यः खलु? तस्य का प्रगतिः जाता? हे सत्यं, यथा वयं चिन्तितवत्यः, अहं वस्त्रस्यूतं सीवनं कृत्वा आनीतवती अस्मि, पश्यतु। अहमपि आनीतवती अस्मि, पश्यतु। उत्तमम् अस्ति, सर्वाः अपि एवमेव कुर्मः। अस्तु अस्तु, कुर्मः। अहम् एतादृशं स्टील् कूपीम् एव सर्वदा उपयोगं करोमि इति चिन्तितवती। बहु सम्यक्, सर्वाः अपि इतः परं स्टील् कूपीम् एव उपयोगं कुर्मः। अस्तु अस्तु। अस्तु तर्हि, अद्य आरभ्य यदा वयं गृहात् बहिः गच्छामः, निश्चयेन वस्तुद्वयं नेष्यामः। एकं वस्त्रस्यूतम्, अनन्तरम् एकां स्टील् कूपीं। सर्वान् अपि सूचयामः च। आम् आम्, निश्चयेन कुर्मः। रोहिणी, अद्यतनविषयः कः? अद्य तु चर्चां कर्तुं कोऽपि मुख्यः विषयः नास्ति, एवमेव जल्पनं कुर्मः। अस्तु, सम्यक्। तर्हि गृहकार्याणि कृत्वा कृत्वा जामीता अस्मि, जल्पनं तु सम्यक् भवति। अस्तु, सर्वाः अद्यतनलघु उपहारस्य विषये जानीमः वा? अस्तु अस्तु, सम्यक्। श्रुति, भवती प्रातः किं कृतवती? अहम् अद्य मसाल् दोसां कृतवती, मम पुत्री बहु इच्छति, अतः। अस्तु, सम्यक्। मसाला दोसा वा? तस्मिन् नवनीतं भवति, मेधोवर्धकम् अस्ति, अहं न इच्छामि। अस्तु अस्तु। सहने, भवती किं कृतवती? अहं तु रुचिकरं पूरी सागुं कृतवती। ओ, पूरी सागु, अत्युत्तमम्। किं पूरी वा? तत् तु तैलेन भर्जितं खाद्यं, तैलमयमेव भवति, अहं न इच्छामि। भवत्याः किं सुमे? अहं केसरी भात् कृतवती। ओ अस्तु। घृतेन कृतं मधुरं वा? अहं तु न इच्छामि, स्थूला भविष्यामि। अस्तु अस्तु। अनिते, वदतु, भवत्याः पाकः कः? अहं कारपोङ्गल् कृतवती। ओ अस्तु। किं कारपोङ्गल् वा? कटुखादनेन बीपी वर्धते। अस्तु अस्तु, तर्हि भवती किं कृतवती? वदतु। अहं तु आरोग्यकरं शाखलादं कृतवती। शाखलादं नाम? शाकलादं नाम वेजिटेबल् सलाड्। ओ अस्तु अस्तु। हे, किन्तु गृहे सर्वे अपि एतत् खादन्ति वा? अहं तु अन्यत् किमपि न पचामि एव, अतः तैः तदेव खादनीयम्।
एवं वा, अस्तु अस्तु। वसन्ते, भवत्याः गृहे प्रातरशनं किम् आसीत्? अहं स्वादिष्टं साधारणं च इडलीकाः साम्बारं च कृतवती। इडली वा? तस्मिन् माषदालः भवति, ग्यास्ट्रिक् जायते, अहं न खादामि। माषदालः नाम? माषदालः नाम उद्दिनबेळे, न जानाति वा? ओ अस्तु। अतः एव वदामि, भवती अपि अस्माभिः सह अक्षरम् आगच्छतु इति। तदानीम् एतादृशः सन्देहः न भवति। सत्यं रे, अग्रिमसप्ताहतः अहमपि पोषकमेलनकक्षाम् आगच्छामि। उत्तमम्, आगच्छतु। सायङ्काले दिनत्रयं भवति। अस्तु अस्तु, ज्ञातम्। सख्यः, एतावत्पर्यन्तम् अहं किमर्थं सर्वाः पृष्टवती उपाहारस्य विषये इत्युक्ते श्वः मम पुत्र्याः जन्मदिनमस्ति, अतः भवतीः आहूय विशेषपाकं करोमि इति चिन्तितवती। एवं वा? आम्, सर्वाः निश्चयेन आगच्छन्तु, अस्तु वा? अस्तु अस्तु, वयं निश्चयेन आगच्छामः। कस्मिन् समये रोहिणी? भोजनार्थम् एव आगच्छन्तु, 12 आगच्छन्ति चेत् पर्याप्तम्। अस्तु अस्तु। श्वः अस्माकं गृहे मिलामः। राम राम। राम राम, पुनर्मिलामः। माधुरी भगिनी आहारस्य विषये किं चिन्तयति इति वयं सर्वे दृष्टवन्तः। इदानीं रोहिण्याः गृहे सा किं खादति, ಅವರ ಡಯಟ್ ಹೇಗಿರುತ್ತೆ ನೋಡೋಣ, ಆಗಚ್ಚಂತು। निश्चये पश्यतु कः अस्ति? आमम्ब, अहं पश्यामि। हरिः ओम्। हरिः ओम् भगिन्यः, आगच्छन्तु आगच्छन्तु। आगच्छन्तु, उपविशन्तु। अहं सन्तुष्टा अस्मि भवत्यः आगतवत्यः। बहु गर्मः अस्ति खलु? सत्यम्, अतः एव पानकं कृतवती अस्मि, आनयामि। पानकं बहु रुचिकरम् अस्ति, धन्यवादाः रोहिणी। स्वागतम्। हे, एतत्तु जलमस्ति, पानकं न। सत्यं माधुरी, केवलं भवत्याः कृते जलं दत्तवती, यतः पानकं तु शर्करामयं भवति, प्रायशः भवती न इच्छति। आमां सत्यं। पुत्री कुत्र गतवती? आह्वयामि, अन्तः अस्ति। निश्चये आगच्छतु। वदतु अम्बा। जन्मदिनस्य शुभाशयाः। निश्चये। धन्यवादाः भगिन्यः। जन्मदिनमिदम् ऐ प्रिय सखे, शन्तनोतु ते सर्वदा मुदम्, शन्तनोतु ते सर्वदा मुदम्, सर्वदा मुदम्। धन्यवादाः भगिन्यः। अस्तु तर्हि अहं भोजनार्थं सिद्धतां करोमि। अस्तु, अहमपि साहाय्यार्थम् आगच्छामि। धन्यवादः, आगच्छतु। निश्चये कस्यां कक्षायां पठति? अहं तृतीयकक्षायां पठामि। अस्तु, उत्तमम्। तर्हि 9मवर्षस्य जन्मदिनं वा? आं भगिनि।
अक्षरं गच्छति वा? आम्, सायङ्काले गच्छामि। अस्तु, उत्तमम्। सर्वाः कृपया भोजनार्थम् उपविशन्तु। पुत्री, जलं स्थापय। आम् अम्बा। अन्नपूर्णे सदा पूर्णे शङ्कर प्राणवल्लभे ज्ञानवैराग्यसिद्ध्यर्थं भिक्षां देहि च पार्वती। श्रुति, अन्नं सारं च आनयतु कृपया। निश्चये माधुरी भगिन्याः कृते शाखलादस्य स्थालिकामपि आनयतु। अस्तु अम्बा। सावधानेन स्वीकुर्वन्तु सर्वाः। अस्तु अस्तु। पूरी सागु सम्यक् अस्ति रोहिणी। धन्यवादः। निस्सङ्कोचेन खादन्तु सर्वाः। जामून् अपि अस्ति। ओ, बहु सम्यक्। निश्चया बहु इच्छति, अतः कृतवती। उत्तमम्। भवती अपि एतत् सर्वं खादति वा? आम्, किञ्चित् खादामि। पङ्क्तिभेदः न भवेत् खलु, तावदेव। ओ, तथा वा? अस्तु तर्हि भवतीम् अपि किञ्चित् परिवेशयामि। खादतु, किमपि न भवति। अस्तु। भोजनं बहु रुचिकरम् आसीत्। सत्यम्। माधुरी, भवती हितबुक् मितबुक् इति आयुर्वेदस्य उक्तिं तु श्रुतवती स्यात्। हितबुक् इत्युक्ते यत् देहाय हितं तत् खादनीयं, मितबुक् इत्युक्ते यावत् आवश्यकं तावत् खादनीयम् इति। आम्, जानामि। वयं भारतीयाः तु विशेषदिनेषु एव मधुरम् इत्यादि खादामः। आम् आम्, सत्यम्। कदाचित् रुचिः अपि आवश्यकी एव। यद् भवतीभिः उक्तं सत्यमेव। कदाचित् यावत् आवश्यकं तावत् खादामः चेत् आरोग्याय हानिः न भवति। अहमपि इतः परं सर्वाणि खाद्यानि खादामि। उत्तमं तर्हि सर्वाः अस्मिन् भानुवासरे भोजनार्थं माधुर्याः गृहं गच्छामः। अस्तु वा? अस्तु अस्तु। निश्चयेन आगच्छन्तु। सर्वाणि खाद्यानि पचामि। अस्तु अस्तु। कृपया सर्वाः कुङ्कुमं स्वीकृत्य गच्छन्तु। भवन्तः अपि सर्वाणि खाद्यानि खादन्ति खलु? हितबुक् मितबुक् ऋतुबुक् इति स्मरणीयम्। धन्यवादाः। राम राम। राम राम, पुनर्मिलामः। अस्मिन् नाटके भागं गृहीतवत्यः भगिन्यः निश्चया, रोहिणी भगिनी, अनिता भगिनी, श्रुति भगिनी, माधुरी भगिनी, सहना भगिनी, सुमा भगिनी, वसन्ता भगिनी निरूपणं कृतवती, सुमती भगिनी च। धन्यवादः। अस्य नाटकस्य निर्देशिका अस्ति सन्ध्या भगिनी। धन्यवादः सर्वेभ्यः।